संस्कृतसम्भाषणस्य कक्षायां भवतां सर्वेषां हार्दं स्वागतम्। कक्षायाः प्रारम्भपूर्वम् अहं भुवनेशलक्ष्यकारमहाभागं निवेदयामि। ते हे मन्त्रम् उक्त्वा कक्षायाः प्रारम्भं करोतु। भुवनेशलक्ष्यकारमहाभागः। भुवनेश महोदय, सम्भवतः ते न शृण्वन्ति, नेट्वर्क् समस्यापि भवितुं शक्यते। प्रदीप महोदय, भवान् वदतु हे मन्त्रम्। आम् आम्। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरं। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं, संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं। संस्कृतस्य कृते जीवन, संस्कृतस्य कृते यजन, आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। तो अस्तु, नमो नमः। धन्यवादः भ्राता। वयं सर्वप्रथमम् एकं लघुगीतं शृणुमः, तत्पश्चात् अग्रे गमिष्यामः। बहु सुन्दरं गीतमस्ति, ध्यानपूर्वक। धन्यवादः। अद्य वयं कक्षायां कालस्य भूतकाल वर्तमानकालस्य अभ्यासं वैज्ञानिक बाल। इदानीं वयं भूतकालस्य अभ्यासं करिष्यामः। मम ध्वनिः सम्यक्तया
आगच्छति वा? मेरी आवाज़ सही से आ रही है? महोदय। अस्तु। महोदय। तर्हि सर्वप्रथमं भूतकालस्य प्रयोगं वयं कुर्मश्चेत् एकः लकारः भवति लङ्लकारः, तस्यापि प्रयोगं भवति, परन्तु प्रत्ययस्य यदा वयं प्रयोगं कुर्मः चेत् तवतु प्रत्ययः भवति एकः, तवतु। तत्र वयं सम्भाषणे तस्य प्रयोगम् अधिकं कुर्मः, यतोहि तत्र सरलं वाक्यं भवति। ध्यानपूर्वकं पश्यन्तु कथं प्रयोगः करणीयः इति। व्यासः महाभारतं लिखति। व्यासः महाभारतं लिखितवान्। व्यासः महाभारतं लिखितवान्। अस्तु। लिखति, लिखितवान्। कृष्णः नवनीतं खादति। कृष्णः नवनीतं खादति। कृष्णः नवनीतं खादितवान्। कृष्णः किं कृतवान्? कृष्णः नवनीतं खादितवान्। खादितवान्। खादति, खादितवान्। रामः अरण्यं गच्छति। रामः अरण्यं गच्छति। रामः अरण्यं गतवान्। रामः किं कृतवान्? रामः अरण्यं गतवान्। रामः अरण्यं गतवान्। गच्छति, गतवान्। गतवान्। लिखति, लिखितवान्। खादति, लिखितवान्। खादितवान्। सः चायं पिबति। सः चायं पिबति। सः चायं पीतवान्। सः चायं पीतवान्। पिबति, पीतवान्। अस्तु। तर्हि वर्तमानकाले भूतकाले किं किं परिवर्तनं भवति इदानीं वयं पश्यामः। बालकः पठति। बालकः पठितवान्। बालकः खादति। बालकः खादितवान्। बालकः क्रीडति। बालकः क्रीडितवान्। बालकः पतति। बालकः पतितवान्। बालकः नयति। बालकः नीतवान्। बालकः पिबति। बालकः पीतवान्। बालकः लिखति। बालकः लिखितवान्। लिखति, लिखितवान्। अस्तु। शिक्षकः गच्छति। शिक्षकः गतवान्। शिक्षकः मिलति। शिक्षकः मिलितवान्। हसति, हसितवान्। ददाति, दत्तवान्। पृच्छति, पृष्टवान्। त्यजति, त्यक्तवान्। स्मरति, स्मृतवान्। तवान् इति वयं योजयामः। अस्तु। अहं गृहं गतवान्। अहम् एकवारं भवन्तः मम सम्पूर्णं गतदिवसस्य दिनचर्यां शृण्वन्तु। गतदिवसे होलिका पर्व आसीत्। गतदिवसे अहं किं किं कृतवान् भवन्तः ध्यानपूर्वकं शृण्वन्तु। अहं गतदिवसे प्रातः 5 वादने उत्थितवान्। 5 वादने उत्थितवान्। तत्पश्चात् अहं दन्तधावनं कृतवान्। दन्तधावन अनन्तरम् अहं भ्रमणार्थं गतवान्। भ्रमण अनन्तरम् अहं गृहम् आगतवान्। गृहम् आगत्य अहं स्नानादिक्रियां कृतवान्। स्नानादिक्रियां कृत्वा अहं सन्ध्यावन्दनं कृतवान्। सन्ध्यावन्दन अनन्तरम् अहं होलिका इति क्रीडितवान्। परस्परं रङ्गस्य प्रयोगं कृतवान्। तत्पश्चात् मध्याह्नकाले पुनः स्नानं कृतवान्। स्नानानन्तरम् अहं किञ्चित् शोधविषये लिखितवान्। तदा पुस्तकम् अपि
अहं पठितवान् लेखं लिखितवान् तत् अनन्तरम् एकं सङ्गीतं श्रुतवान् श्रुतवान् शृणोति श्रुतवान् सङ्गीतं श्रुत्वा किञ्चित् निद्रां स्वीकृतवान् निद्रां स्वीकृत्य सायङ्काले पुनः सन्ध्यावन्दनं कृतवान् शयनं कृतवान् एवं प्रकारेण गतदिवसस्य मम दिनचर्या आसीत् भवन्तः गतदिवसे किं किं कृतवन्तः ये पुरुषाः सन्ति कक्षायां ते एकमेकं वाक्यं वदन्तु केवलं पुरुषाः भगिन्यः न भ्रातरः एव वदन्तु भवन्तः गतदिवसे किं किं कृतवान् एकमेकं वाक्यं वदन्तु जो कक्षा में पुरुष साथी हैं वो एक एक वाक्य बोलेंगे गतदिवसे अहं पक्वटिकां खादितवान्। ओ बहु उत्तमं भङ्गं पीतवान् वा न महोदय, अहं न पीतवान्। भङ्गं न पीतवान् तर्हि तु जनाः तु भङ्गस्य प्रयोगमपि कुर्वन्ति अस्तु अन्याः जनाः किं किं कृतवन्तः गतदिवसे अहं गतदिवसे मन्दिरं गतवती। भगिनी इदानीं भवती न वदतु केवलं पुरुषाः पवन महोदय भवान् वदतु गतदिवसे भवान् किं कृतवान् पवन मदान् आं वदतु अहं गतदिवसे चलच्चित्रं दर्शयितुं गतवान्। आं चलच्चित्रं दृष्टवान् I don't know. चलच्चित्रं दृष्टवान्। अहं गतदिवसे चलच्चित्रं दृष्टवान्। द कश्मीर फाइल चलच्चित्रं वा यस् या आम् अस्तु अहमपि दृष्टवान् अस्तु बहु उत्तमम् अन्य किं कृतवान् तर्हि भवन्तः एवं प्रयोगं कर्तुं शक्नुवन्ति गतवान् पठितवान् दृष्टवान् खादितवान् हसितवान् लिखितवान् इति भूतकाले एवं प्रयोगः भवति इदानीं ध्यानपूर्वकं पश्यन्तु महिलानां कृते अस्ति युवती पुस्तकं पठति युवती पुस्तकं पठितवती युवती पुस्तकं पठितवती बालिका निद्रां करोति बालिका निद्रां कृतवती बालिका किं कृतवती बालिका निद्रां कृतवती सा देवालयं गच्छति सा देवालयं गतवती एषा क्षीरं पिबति एषा क्षीरं पीतवती एषा किं कृतवती एषा क्षीरं पीतवती अस्तु तर्हि पठति पठितवती खादति खादितवती क्रीडति क्रीडितवती पतति पतितवती नयति नीतवती पिबति पीतवती लिखति हितवती गच्छति गतवती मिलति मिलितवती हसति हसितवती ददाति दत्तवती पृच्छति पृष्टवती त्यजति त्यक्तवती स्मरति स्मृतवती अस्तु चिन्तयन्तु इदानीम् अहम् एका महिला अस्मि अहं गतदिवसे किं किं कृतवती इति सम्पूर्णदिनचर्यां श्रावयामि भवन्तः ध्यानपूर्वकं शृण्वन्तु इदानीम् अहं महिला अस्मि इति चिन्तयन्तु अहं प्रातः 5 वादने उत्थितवती तत्पश्चात् अहं भ्रमणार्थं गतवती भ्रमण अनन्तरं पुनः गृहम् आगतवती गृहे आगत्य चायं पीतवती चायं पीत्वा स्नानं कृतवती स्नानानन्तरं पूजा अर्चनां कृतवती तत्पश्चात् अहं पाठं पठितवती लेखं लिखितवती गीतं गीतवती प्रश्नं पृष्टवती धनं दत्तवती तदनन्तरं किञ्चित् ज्ञानं ज्ञातवती
एकं मधुरं सङ्गीतं श्रुतवती। मध्याह्ने अहं भोजनं खादितवती। भोजनानन्तरं शयनं कृतवती। तत्पश्चात् अहं क्रीडां क्रीडितवती। क्रीडायाः अनन्तरं किञ्चित् विश्रामं कृतवती। विश्रामानन्तरम् अहं दूरवाण्या वार्तालापं कृतवती। तत्पश्चात् सायङ्काले भोजनं पक्तवती। पचाने को पकाया, पक्तवती। भोजनं पक्त्वा भोजनं खादितवती। रात्रिकाले शयनं कृतवती। एवं प्रकारेण दिनचर्या अस्ति। गतदिवसे भवत्यः याः भगिन्यः सन्ति कक्षायां ताः वदन्तु केवलम्। इदानीं पुरुषाः न वदिष्यन्ति, भगिन्यः एव वदन्तु। भवत्यः गतदिवसे किं किं कृतवत्यः एकमेकं वाक्यं वदन्तु। भगिन्यः स्वेच्छया वदन्तु। नमो नमः महोदय। नमो नमः। वदतु भगिनि। गतदिवसे अहं पञ्चवादने उत्थितवती। आम्। तत्पश्चात् पाकशालायाम् आगतवती। आम्, बहु उत्तमम्। तदनन्तरं चायनिर्माणं कृतवती। बहु उत्तमम्। तत्पश्चात् तत्पश्चात् स्नानार्थं गतवती। आम्, बहु उत्तमम्। भोजनं पचितवती। आम्, पक्तवती। पक्तवती। पक् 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 पक्तवती। आम्। अस्तु। तदनन्तरं किंचित सफाई के लिए क्या बोलेंगे महोदय? स्वच्छतां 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 कृतवती। मार्जनं मार्जनं कृतवती, है ना। मार्जितवती भी बोल कृतवती। सकती हो। मार्जितवती, अस्तु मार्जितवती। अस्तु अस्तु। तत्पश्चात् द्विवादने आम्। किञ्चित् विश्रामं कृतवती। आम्, बहु उत्तमम्। तदनन्तरं पुनः चायनिर्माणं कृतवती। आम्। किञ्चित् विद्यालयस्य कार्यं कृतवती। उत्तमम्। अस्तु। धन्यवादः भगिनी, बहु उत्तमरूपेण भवती उक्तवती। अन्याः का वदिष्यन्ति स्वेच्छया वदन्तु। अहं गतदिवसे षड्वादने उत्थितवती। आम्। षड्वादने दन्तधावनं कृतवती। बहु उत्तमम्। सप्तवादने स्वल्पाहारं कृतवती। बहु उत्तमम्। तत्पश्चात् तत्पश्चात् 7:30 9 पर्यन्तम् अहं पठितवती। बहु उत्तमम्। 10 स्नानं कृतवती। बहु उत्तमम्। स्नानं कृत्वा स्नानं कृत्वा 10:30 पूजां कृतवती। आम्, बहु उत्तमम्। 11:00 12:00 पर्यन्तं पाचितवती। आम्, भोजनं पक्तवती। भोजनं पाचितवती। आम्। सार्धद्वादशवादनतः 12:30 भोजनं कृतवती। आम्, बहु उत्तमम्। अस्तु। तत्पर्यन्तम् आम् भगिनी, भवती सम्पूर्णं दिनचर्यां लिखित्वा प्रेषयतु मम पार्श्वेन। अन्या भगिनी निशि अरोरा भगिनी, भवत्यपि एकमेकं वाक्यं वदन्तु। प्रणाम महोदय। नमो नमः। गतदिवसे अहं 3 वादने उत्तिष्ठवती। 3 वादने उत्थितवती। 3 वादने उत्तिष्ठवती। तदनन्तरं अहं दन्तमार्जनं कृतवती। दन्तधावनं कृतवती। दन्तधावनं कृतवती। कृतवती। पश्चात् अहं व्यायामं कृतवती।
तदनन्तरं सार्धचतुर्वादने स्नानं कृतवती। उत्तमम्। पश्चात् पञ्चवादने पूजा अर्चनां कृतवती। बहु उत्तमम्। तत्पश्चात् आम्। भोजनं पक्तवती। पक्तवती। बहु उत्तमम्। आम्। तदनन्तरं तदनन्तरं कार्यालयं गतवती। प्रति गतवती। बहु उत्तमम्। अस्तु, अन्याः सोम्टी इति नाम्ना एका भगिनी अस्ति, सोम्टी चौधरी। सम्भवतः अद्य नूतना गता वा? सोम्टी भगिनी अस्ति कक्षायाम्? अस्तु, भवत्यः एवं प्रकारेण प्रयोगं कर्तुं शक्नुवन्ति। अहं वक्तुं शक्नोमि महोदय? आं, वदतु। यः अहं सार्धपञ्चवादने उत्थितवती, तत्पश्चात् अहं दन्तधावनं कृतवती। उत्तमम्। तदनन्तरम् अहं स्नानं कृतवती। उत्तमम्। तदनन्तरम् अहं बहिः गतवती। तत्पश्चात् अहं होलिका क्रीडितवती। आम्। सार्धत्रिवादने अहं स्नानं कृतवती पुनः। तत्पश्चात् अहं भोजनं खादितवती। उत्तमम्। तदनन्तरम् अहं डीजे इत्यस्य उपरि नृत्यं कृतवती। आं, बहु उत्तमम्। तदनन्तरं सार्धद्वादशवादने अहं शयनं कृतवती। बहु उत्तमं, बहु उत्तमम्। अस्तु, तर्हि भवन्तः एवं प्रकारेण दिनचर्यां वक्तुं शक्नुवन्ति। पुरुषाः अहं गतवान्, अहं लिखितवान्, अहं पठितवान्। महिलाः अहं गतवती, अहं लिखितवती, अहं पठितवती। परन्तु बहूनां क्रियाणाम् आवश्यकता भवति। तर्हि यदि क्रियायाः ज्ञानं नास्ति चेत् किं करोतु? कृतवती, भोजनं कृतवती, लेखनं कृतवती। यदि ज्ञानम् अस्ति चेत् अत्र भवन्तः पश्यन्तु, खादितवती, क्रीडितवती, ये क्रियाएं हैं और इनमें भूतकाल के स्त्रीलिंग और पुल्लिंग दोनों के लिखे हैं इधर। खादितवान, खादितवती, क्रीडितवान, क्रीडितवती आप लोगों को दिखाई दे रहा होगा। इससे आप लोग और भी अभ्यास कर सकते हैं। कुल 62 धातु हैं, तो 62 आप लोग वाक्य बना सकते हैं। इनमें वही क्रियाएं जिनका हम ज़्यादातर प्रयोग करते हैं, उठने, बैठने, सोने। अस्तु, इदानीम् अग्रे चलामः। एकः बालकः, एकः बालकः, एका बालिका, एकं पुष्पम्। कः बालकः? एकः बालकः। का बालिका? एका बालिका। किं पुष्पम्? एकं पुष्पम्। अस्तु, एकः, एका, एकम। संख्या विशेषण का लिंग वही होगा जो विशेष्य का होगा। जैसे बालक, बालक का संख्या विशेषण क्या है? एक। बालक पुल्लिंग है तो यहाँ पे आ जाएगा एकः। बालिका स्त्रीलिंग है तो एकम की जगह क्या आ जाएगा? एका। पुष्पम नपुंसकलिंग में तो इसमें आ जाएगा एकम, एकः, एका, एकम। वृक्षः, एकः वृक्षः। स्थालिका, एका स्थालिका। फलम, एकम फलम। अस्तु, पुनः पश्यन्तु। बालकद्वयं, बालकद्वयं, बालिकाद्वयं। दो बालक हैं। अब देखो, आपको बहुत सरल रूप से इसे वाक्य बनाने। बालकद्वयं, बालिकाद्वयं, पुष्पद्वयं, वृक्षद्वयं, स्थालिकाद्वयं, फलद्वयं। द्वयम् इति योजयन्तु। अस्तु, त्रयः बालकाः चेत् त्रयः बालकाः, तिस्रः बालिकाः, त्रीणि पुष्पाणि। त्रयः बालकाः, तिस्रः बालिकाः, त्रीणि पुष्पाणि। बहुवचनम्। त्रय पुल्लिंगे त्रयः, स्त्रीलिंगे तिस्रः, नपुंसकलिंगे त्रीणि इति वयं वदामः। वृक्षाः
तर्हि त्रयः वृक्षाः, स्थालिकाः तिस्रः स्थालिकाः, फलानि त्रीणि फलानि, त्रयः तिस्रः त्रीणि। अस्तु, मनुष्याः, 3 मनुष्य हैं तो क्या कहेंगे उनको? मनुष्याः त्रयः त्रय मनुष्य त्रयः मनुष्याः, उत्तमम्। महिलाः तिस्रः तिस्रः महिलाः। अस्तु, पुस्तकानि त्रीणि पुस्तकानि त्रीणि पुस्तकानि, उत्तमं भगिनि। चत्वारः बालकाः, चतस्रः बालिकाः, चत्वारि पुष्पाणि। तथैव चत्वारः वृक्षाः, चतस्रः स्थालिकाः, चत्वारि चत्वारः चतस्रः। एक से लेकर 4 तक तीनों लिंगों में रूप चलते हैं। 2 के लिए आप लोग निश्चिंत रहिए, द्वयम लगा दो पीछे। और द्वे पुल्लिंग में द्वौ, स्त्रीलिंग में और नपुंसकलिंग में द्वे द्वे भी लगा सकते हैं, जैसे द्वौ बालकौ, द्वे बालिके, द्वे पुष्पे। परंतु अगर आपको द्विवचन का रूप याद नहीं हो, द्वयम लगा दो तीनों लिंगों में, बालकद्वयम, बालिकाद्वयम, सभी जगह पुष्पद्वयम, वृक्षद्वयम, स्थालिकाद्वयम, इनका प्रयोग करके आप एक वचन में वाक्य बना दो। बालकद्वयम गच्छति, बालिकाद्वयम गच्छति, पुष्पद्वयम विकसति। अस्तु, त्रयः पुल्लिंग में, स्त्रीलिंग में तिस्रः, नपुंसकलिंग में त्रीणि इति भवति। चत्वारः चतस्रः चत्वारि। एतत् परिवर्तनं परस्परम् अन्तरं भवन्तः सम्यक् रूपेण जानन्तु। पञ्चतः आरभ्य 29 पर्यन्तं बहुवचनं भवति। पञ्चबालकाः त्रिषु लिङ्गेषु सदृशं भवन्ति अग्रे। पञ्चबालकाः, पञ्चबालिकाः, पञ्चपुष्पाणि, पञ्चवृक्षाः, पञ्चस्थालिकाः, पञ्चफलानि। पुल्लिंगे अपि पञ्च, स्त्रीलिंगे अपि पञ्च, नपुंसकलिंगे अपि पञ्च। अत्र परिवर्तनं न भवति। अस्तु, तर्हि भवन्तः संख्याम् अवगतवन्तः वा? आप लोगों को संख्या समझ में आ गई? आं महोदय। अस्तु, अग्रे चलामः। महोदय, आम्, पृच्छतु। यदा वयं लिखामः बालिकाद्वयम्, आम्, एवं प्रकारेण बालिका त्रयम्। आम, अगर आप लोग चाहो कि आ नहीं रहा आपको पुल्लिंग स्त्रीलिंग, तो आप बालिका त्रयम गच्छति एक वचन में वाक्य बना दो। 3 बालिकाओं को समूह, बालिका त्रयम, और बालक त्रयम, पुष्प त्रयम, तीनों में त्रयम लगा दो पीछे। तो बालिका चतस्रम, बालिका चतुष्टयम, फिर वहां तो आपको अगर 4 है तो बालिका चतुष्टयम। चतुष्टयम्। आम, अस्तु, बालक चतुष्टयम। इदानीं वयं भोजनस्य नामानि ज्ञास्यामः। कं कं धन्यवाद। भोजनं किं किं वदामः ध्यानपूर्वकं पश्यन्तु। खीर इति भवति, तस्य नाम अस्ति पायसं। किं नाम अस्ति? पायसं। अस्तु, द्वितीय अस्ति अत्र पराठा, अस्य भवति पोलिका। किं भवति अस्य नाम? पोलिका संस्कृतभाषा। तृतीयम् अन्नं, तत्र ओदनं भवति। ओदनं भवन्तः जानन्ति, चावल को ओदनम भी बोलते हैं और अन्नम भी बोल देते हैं। अन्न में सभी अन्न आ जाते हैं। अन्नम। रोटिका का, रोटिका। परपटः, परपटः। पापड़ को क्या कहेंगे? परपटः। अस्तु, अचारस्य कृते अवलेहः। किं वदामः? अवलेहः। भवन्तः तु पनीरस्य साकं द्रष्टुं शक्नुवन्ति। आप लोगों को पनीर की सब्जी दिखाई दे रही होगी, लेकिन वो अचार है। अचारस्य कृते किं वदामः? अवलेहः। घी, अस्य संस्कृतभाषायां नाम अस्ति घृतं। व्यञ्जनं, व्यञ्जनं। मिश्रितशाकम् अस्ति चेत् व्यञ्जनं। छाछ, अस्य संस्कृतभाषायां नाम अस्ति तक्रं। किं नाम अस्ति? तक्रं। अन्यं शाकं भवति चेत् तत्र वयं वदामः
सांभर अस्य शाकम् अस्ति चेत् क्वथितम्। अस्तु, शूर्पः सारः दाल के दो नाम है। तत्पश्चात शष्कुली अस्य नाम किमस्ति शष्कुली। हिंदी भाषायां किमस्ति अहमपि न जानामि। शष्कुली, शष्कुली पूड़ी को भी बोलते हैं जो अपन खाते हैं ना। इडली भवति, इडली सांबर भवन्तः खादन्ति संभवतः। संस्कृत भाषायाम् अस्ति इडलिका। किं नाम अस्ति? इडलिका। अग्रे भवन्तः पश्यन्तु वटकम्। वटकम् अस्ति संभवतः गुजराती डिश अस्ति एषा वटकम्। डोसा, डोसा आप लोग खाते होंगे। अस्य संस्कृत भाषायां नाम अस्ति उपसेचनम्। अस्तु, उपमा। पोहे अस्य नाम अस्ति पृथुकः। पोहो को संस्कृत में बोलते हैं पृथुकः। पुरी को बोलेंगे पुरिका। किं वदामः? पुरिका। तत्पश्चात् पश्यन्तु नवनीतम्। नवनीतं जानन्ति भवन्तः? मक्खन। अस्य संस्कृत भाषायां नाम अस्ति नवनीतम्। दधि, नारिकेलम्, तैल इत्युक्ते तैलम्, टोफी चाकलेहः, चाकलेह, गुड, गुडः। अस्तु, एतद् भवन्तः सम्यक्तया ज्ञातवन्तः। हलवे को बोल देते हैं लप्सिका। एक निमेषम। किञ्चिदन्य परिचयं कृत्वा वयम् अग्रे गमिष्यामः। साइकिल अस्य संस्कृत भाषायां किं नाम अस्ति? द्विचक्रिका। किं नाम? द्विचक्रिका। द्विचक्रिका यानम्। यदि वयं मोटरसाइकिल इति वदामश्चेत् किं यानम् इति योजयामः? द्विचक्रयानम्। द्विचक्रयानम्। कार्यानम्। अभिदानीं भवन्तः पृथक् पृथक् नाम न ज्ञातुं शक्नुमः, तर्हि यानम् इति योजयन्तु। येन माध्यमेन भवन्तः कुत्रापि यातायातं करोति चेत् यानं। कार्यानम्। अयोगामी, शीघ्रं यः गच्छति सा अयोगामी। बुलेट ट्रेन अयोगामी। विमानम्, आकाशमार्गेण यः गच्छति, यत् गच्छति तत् विमानम्। भारवाहकम्, भारं वहति ट्रक। अस्य संस्कृत भाषायां नाम अस्ति भारवाहकम्। भारवाहकम्। नौका, लोकयानम्। त्रिचक्रिका, चक्रत्रयमस्ति तर्हि त्रिचक्रिका ओटो। अस्य त्रिचक्रिका इति नाम अस्ति, अथवा ओटो यानमपि भवन्तः वक्तुं शक्नुवन्ति। अश्वशकटम, गाड़ी को शकटम बोलते हैं। अश्व अस्ति चेत् अश्वशकटम। अस्तु, अत्र भवन्तः पश्यन्तु। बालः दण्डः ताडयति। बालः दण्डः ताडयति। बालः दण्डेन ताडयति। बालः दण्डेन ताडयति। बालः चषकः पिबति। बालः चषकेण पिबति। बालः चषकेण पिबति। बालः केन पिबति? बालः चषकेण पिबति। चषकः चषकेण। सा हस्तः भोजनं करोति। सा हस्तः भोजनं। सा हस्तेन भोजनं करोति। सा हस्तेन भोजनं करोति। सा केन भोजनं करोति? सा हस्तेन भोजनं करोति। हस्तेन हस्तेन भोजनं करोति। करोति। बालिका कन्दुकः क्रीडति। बालिका कन्दुकेन क्रीडति।
कन्दुकः कन्दुकेन, चषकः चषकेन, हस्तः हस्तेन, दण्डः दण्डेन, शिक्षकः दण्डेन ताडयति। शिक्षकः केन ताडयति? शिक्षकः दण्डेन। दण्डेन सः दण्डेन ताडयति। बालकः चमसेन दुग्धं पिबति। चमसेन दुग्धं पिबति। महोदयः शिक्षकः सुधाखण्डेन लिखति। सुधाखण्ड चोक, सुधाखण्डेन लिखति। बालकः चषकेन जलं पिबति। चषकः चषकेन। रमेशः अस्ति, हस्तः ददाति। रमेशः हस्तेन ददाति। रमेशः केन ददाति? रमेशः रमेशः हस्तेन ददाति। अस्तु, रमेशः दन्तकूर्चः दन्तधावनं। वाक्यं वदन्तु। रमेशः दन्तकूर्चेन दन्तधावनं करोति। ब्रशस्य नाम अस्ति दन्तकूर्च। रमेशः केन दन्तधावनं करोति? रमेशः दन्तकूर्चेन दन्तधावनं करोति। रमेशः फेनकं स्नानम्। अस्तु, वाक्यं वदन्तु। रमेशः फेनकेन स्नानं करोति। रमेशः फेनकेन स्नानं करोति। आम्, केन स्नानं करोति? फेनकेन स्नानं करोति। उत्तमं। रमेशः वाहनं गच्छति। वाक्यं वदतु। रमेशः वाहनेन गच्छति। रमेशः केन गच्छति? वाहनेन गच्छति। अस्तु, कन्दुकः क्रीडति। वदन्तु। रमेशः कन्दुकेन रमेशः कन्दुकेन क्रीडति। अस्तु, रमेशः उपनेत्रं पश्यति। वाक्यं वदतु। रमेशः उपनेत्रं पश्यति। चलचित्रं पश्यति। चलचित्रं पश्यति। रमेशः कन्दुकेन क्रीडति। उपनेत्रेण पश्यति। उपनेत्र चश्मा को हम लोग संस्कृत क्या बोलते हैं? उपनेत्रम। उपनेत्रम। रमेशः उपनेत्रेण पश्यति। रमेशः उपनेत्रेण पश्यति। हस्तः हस्तेन। हस्तेन किं किं भवति? रमेशः हस्तेन ताडयति। हस्तेन ताडयति। हस्तेन वयं किं किं कुर्मः? हस्तेन लिखति। हस्तेन वयं रमेशः हस्तेन लिखति। अस्तु, हस्तेन वादयति। हस्तेन खादति। नहीं, इसमें क्या है? हस्तेन पिबति। वादयति, बजाना, हाथ से बजाते हैं ना। हस्तेन वादयति। हस्तेन हस्तेन क्रीडति। हस्तेन दर्शयति। हस्तेन खादति। हस्तेन कण्डूयति। कण्डूयति इत्युक्ते भवन्तः जानन्ति वा कण्डूयनं किमस्ति? बॉल। महोदय, आं, वदतु। बॉल। महोदय, एकं प्रश्नम् अस्ति। आम्, एकः प्रश्नः अस्ति। खादयति और खादति में क्या डिफरेंस है? खादयति मतलब खिलाना, खादति मतलब खाना, है ना। छात्रः भोजनं खादति। छात्र भोजन खाता है। माता भोजन खिलाती, माता भोजनं खादयति। अस्तु जी, ओके, अस्तु। कण्डूयति खुजलाना, खुजली चलती है ना। वानरः कण्डूयति। मार्जयति हस्तेन मार्जयति। मार्जनं करोति, सफाई करना। स्वीकरोति करोति। हस्तः हस्तेन। अस्तु, तो एन आपको पीछे लगा देना। हस्तेन, मुखेन, छत्रेण। इदानीं पश्यन्तु। सः छुरिकया कर्तयति। सः छुरिकया कर्तयति। छुरिका छुरिकया। युवकः द्विचक्रिकया गच्छति। युवकः द्विचक्रिकया गच्छति। युवकः कया गच्छति?
युवकः द्विचक्रिकया गच्छति। सा पत्रिकया नौकां करोति। सा पत्रिकया नौकां करोति। सा कया नौकां करोति? सा पत्रिकया नौकां पत्रिकया नौकां करोति। नौका बनाती है मतलब नौका को करती है। बालिका नासिकया जिघ्रति। बालिका नासिकया पुष्पं जिघ्रति। नासिका नासिकया, पत्रिका पत्रिकया। अस्तु। रमेशः द्विचक्रिका गच्छति। रमेशः, आप लोग वाक्य बनाते जाइए। रमेशः द्विचक्रिकया गच्छति। उत्तमं। रमेशः मापिका मापयति। रमेशः मापिकया नापयति। मापयति, बहु उत्तमं। मापयति। धन्यवादः। रमेशः नासिका जिघ्रति। रमेशः नासिकया जिघ्रति। बहु उत्तमं। रमेशः स्थालिका आनयति। गिरिजा भगिनी। रमेशः स्थालिकया स्थालिकया आं स्थालिकया आनयति। रमेशः माला अलङ्करोति। निशि भगिनी। रमेशः मालया अलङ्करोति। आम्, उत्तमं। रमेशः शिला निर्माति। प्रिया भगिनी। रमेशः शिलाया निर्माति। शिलया निर्माति। शिला शिलया, माला मालया, शिला के द्वारा निर्माण करता है ना, तो शिलया। स्थालिका स्थालिकया, नासिका नासिकया। अस्तु। बालिका कूप्या जलं पिबति। बालिका कूप्या जलं पिबति। कूपी कूप्या। एषा अंकनी चित्रं लिखति। अंकन्या चित्रं लिखति। अंकनी अंकन्या। सा द्रोणी जलं नयति। सः द्रोण्या जलं नयति। द्रोणी द्रोण्या। सः लेखनी लिखति। सः लेखन्या लिखति। लेखनी लेखन्या। सः कया लिखति। सः लेखन्या लिखति। लेखन्या लिखति। अस्तु। रमेशः कर्तरी कर्तयति। रमेशः कर्तर्या कर्तयति। रमेशः दर्वी परिवेशयति। वाक्यं वदतु। रमेशः दर्व्या, ई की जगह या लगा दो, बस बड़ी वाले जितने भी शब्द उसमें ई की जगह या लगा दो, और आ वाले हैं उनमें अया लगा दो। तो दर्व्या परिवेशयति। अंगुली दर्शयति। वाक्यं वदतु। रमेशः अंगुल्या दर्शयति। अस्तु। दूरवाणी शृणोति। वदन्तु। रमेशः दूरवाण्याः दर्शयति। रमेशः दूरवाण्या शृणोति। शृणोति। मार्जनी मार्जयति। रमेशः मार्जन्या मार्जयति। रमेशः मार्जन्या मार्जयति। सम्मार्जनी मार्जयति। रमेशः सम्मार्जन्याः मार्जयति। मार्जयति। अस्तु। महोदय सम्मार्जनी सम्मार्जनी का मतलब झाड़ू। उमार्जनी मतलब पोछा, है ना। अस्तु अस्तु। मार्जनी मार्जयति, पोछे से पोछा लगाता है। सम्मार्जनी मार्जयति, झाड़ू से झाड़ू लगाता है। सम्मार्जयति होता है, इसमें मार्जयति लिखा है, इसका किस्सा और लगा लेना। सम्मार्जयति झाड़ू लगाना। भवत्या भवन्तः एकवारं ध्यानपूर्वकं पश्यन्तु। अहं सुधाखण्डेन लिखामि। अहं लेखन्या लिखामि। अहं हस्तेन लिखामि। अहं वर्णलेखन्या लिखामि। अस्तु। अहं
पुस्तकेन पठामि। भवत्यः केन केन किं किं कुर्वन्ति इति वदन्तु। यथा अहं दन्तकूर्चेण दन्तधावनं करोमि, अहं हस्तेन ताडयामि, अहं दूरवाण्या वार्तालापं करोमि, अहं ध्वनियन्त्रेण ध्वनिं शृणोमि, अहं मुखेन वाक्यं वदामि, अहं सुधाखण्डेन लिखामि। एवं प्रकारेण भवत्यः अपि वाक्यानि वदन्तु एकमेकं। भवत्यः भवन्तः सर्वे केन केन कया कया किं किं कुर्वन्ति। अहम् अङ्कन्याः लेखं लिखामि। अंकन्या विसर्ग नहीं रहेगा, है ना। अंकनी अंकन्या तृतीया विभक्ति में विसर्ग नहीं अङ्कन्या रहेगा। आम् उत्तमम्। अन्याः अपि वदन्तु। अहं पादेन विश्वविद्यालयं गच्छामि। बहु उत्तमम्। पादाभ्यां गच्छामि, दोनों पैरों से जाती हो ना, पादाभ्यां। आम्। या फिर पादद्वयेन विश्वविद्यालयं गच्छामि। द्वये लगा दो, द्वयेन। अस्तु। अहं कार्यानेन चिकित्सालयं गच्छामि। आम् बहु उत्तमम्। अस्तु। अहं दूरवाण्यां संस्कृतसम्भाषणं करोमि। आम् दूरवाण्या संस्कृत। बहु उत्तमम्। अन्यः भवन्तः केन केन किं किं कुर्वन्ति वाक्यं वदन्तु। सभी को एक एक वाक्य बोलना है स्वेच्छा से। आम्। अहं वर्णलेखन्या चित्रं निर्मामि। निर्मामि। निर्मामि है ना, निर्मामि निर्माण निर्मामि। करते। उत्तमम्। जी। अस्तु। अन्यः अपि वदन्तु केन केन किं किं कुर्वन्ति। अहं कन्दुकेन क्रीडामि। आम् बहु उत्तमम्। अहं हस्तेन भोजनं पचामि। बहु उत्तमम्। अस्तु। लिप्तिरेखा भगिनी, लिप्तिरेखा भवती केन केन वदतु वाक्यम्। अहं लेखन्या गप्पं लिखामि। किं लिखति भवती। पाठं लिखामि न। अस्तु अस्तु। आम्। महोदय अंकनी किम्? अंकनी मतलब पेंसिल ओके। है ना, लेखनी मतलब अस्तु पेन, अस्तु वर्ण लेखनी अस्तु। मतलब कलर वाली पेन, जो कलर करते हैं ना जी हम, जी जी वर्ण जी जी लेखनी। जी धन्यवाद। अस्तु तर्हि भवन्तः सर्वे एवं प्रकारेण वाक्यानि वक्तुं शक्नुवन्ति। अहं लेखन्या लिखामि, मुखेन खादामि, हस्तेन ददामि, चमसेन करो। अस्तु इदानीम् एकं प्रयोगम् इतोपि पश्यामः। रामः लक्ष्मणः रामेण सह गच्छति। रामः रामेण सह। पिता पुत्रेण सह क्रीडति। सखी सख्या सह सम्भाषणं करोति। भगिनी भगिन्या सह पश्यति। अस्तु। राजेशः मनीषेण सह पठति। राजेशः केन सह पठति। राजेशः मनीषेण सह पठति। अभिषेकः प्रकाशः लिखति। वाक्यम्। अभिषेकः प्रकाशेन सह लिखति। अस्तु। भगिनी अनुजः सह नृत्यति। भगिनी अनुजेन सह नृत्यति। पिता पुत्री सह क्रीडति। पिता पुत्र्या सह क्रीडति। पुत्रः जननी सह गच्छति। पुत्रः जनन्या सह गच्छति। अनुजा भगिनी सह खादति। अनुजः भगिन्या सह खादति। भगिनी भगिन्या सह, जननी जनन्या सह, पुत्री पुत्र्या सह, अनुजः अनुजेन सह। सह के योग में तृतीय विभक्ति होती है, जिसके साथ जहाँ पर ऐसा वाक्य आ जाए वहाँ आपको तृतीय विभक्ति करना है। या जो हमने पढ़ा वो तृतीय विभक्ति थी, मतलब पुत्र से पुत्रेण, छात्र से छात्रेण। मैं छात्र के साथ जाता हूँ, अहम छात्रेण सह गच्छामि। मैं पिता के साथ जाता हूँ, अहम जनकेन सह गच्छामि। भवन्तः भवत्या केन सह किं किं करोति, केन सह गच्छन्ति, केन सह भोजनं कुर्वन्ति,
एकमेकं वाक्यं वदन्तु। यथा अहं मित्रेण सह भोजनं करोमि, अहम् अनुजेन सह वार्तां करोमि। अहम् अध्यापिकाः सह गच्छति। अध्यापिकया सह गच्छामि। अस्तु, अहम् अहं मम परिवारेण सह उद्याने गच्छामि। आम्, बहु उत्तमम्। अन्यः अध्यापिकाः नहीं होगा महोदय, नहीं, अध्यापिका तृतीय में बन जाएगा, अध्यापिकया, है ना, अध्यापिकया। आम् अस्तु। अया लगा देना है ना, अहम अध्यापिकया सह गच्छामि। अस्तु, अन्ये अहं भगिन्या सह विश्वविद्यालयं गच्छामि। आम्, बहु उत्तमम्। सीता रामेण सह वनम् अगच्छत्। बहु उत्तमम्। गतवती, सीता रामेण सह वनं गतवती। अस्तु, पिता पुत्रेण सह, पुत्र जनकेन सह। अस्तु, एन सह इति वयं योजयामः। तृतीय विभक्ति आपको लगानी, जिसके साथ भी आप जाएं आए। धन्यवादः। अहं पुत्रेण सह टङ्कण कार्यं करोमि। अहं पुत्रेण सह टङ्कणकार्यं करोमि। उत्तमम्। इदानीं पश्यन्तु, मीनः जलेन विना न जीवति। मीनः जलेन विना न जीवति। वाहनं तैलेन विना न चलति। वाहनं तैलेन विना न। माता पुत्रेण विना भोजनं न करोति। मानवः वृक्षेण विना न जीवति। मानवः वृक्षेण विना न जीवति। वृक्षेण विना। अस्तु, विना के योग में भी तृतीय विभक्ति हो जाती है ऐसे ना। अहम पुस्तकेन विना न जीवामि। अहम पुस्तकं पठामि। अहम जनन्या विना न जीवामि। अहम शाकेन विना भोजनं न करोमि। अहम ध्यानेन विना दिवसे किमपि कार्यं न करोमि। तो विना इत्यपि योजयित्वा भवन्तः वाक्यं वक्तुं। अस्तु, तर्हि भवन्तः प्रयासं कुर्वन्तु। भवन्तः इदानीं 12 जनाः कक्षायां सन्ति। अहं वायुना विना न जीवामि। आं, बहु उत्तमम्। वयं प्राणवायुना विना न जीवन्ति। न जीवामः। वयं प्राणवायुना विना न जीवामः। जीवामि, जीवामः। वयं के साथ में मह लगाना है ना। पठामि, पठामि। अस्तु महोदय। अस्तु, धन्यवादः। इदानीम् अस्माकं समयः अपि सम्पूर्णः। भवन्तः कक्षायां समागताः, बहु धन्यवादस्य पात्राः सन्ति भवन्तः। मध्ये अवकाशं स्वीकृत्य अपि पुनः भवन्तः कक्षायाम् आगताः। श्वः वयं भविष्यकालस्य अभ्यासं करिष्यामः। कस्य कालस्य? भविष्यकालस्य। यथा अद्य वयं भूतकालस्य अभ्यासं कृतवन्तः, श्वः भविष्यकालस्य अभ्यासं करिष्यामः। अनन्तरम् अस्य अभ्यासं करिष्यामः। अस्तु, सम्बन्धानां ज्ञानं करिष्यामः। सम्बन्धे कं कं किं किं वदामः। वस्त्राणां संस्कृतभाषायां किं वदामः। वर्णानां ज्ञानं करिष्यामः। श्वः भवन्तः कक्षायाम् आगच्छन्तु। वृषाणां कस्य रसस्य भवति। अस्तु, पितुः सम्बन्धानां पुनः अभ्यासं करिष्यामः षष्ठीविभक्त्या सह। एवं प्रकारेण अस्माकं दिवसस्य कक्षा भविष्यति। भवन्तः सर्वे समयेन कक्षायाम् आगच्छन्तु। इदानीम् अहम् एकां हास्यकणिकां स्थापयित्वा कक्षायाः विरामं करिष्यामि। हास्यकणिकां जानन्ति भवन्तः? न महोदय। हास्यकणिका इत्युक्ते जोक्स्। जोक्स्। आम्, उत्तमम्। हास्यकणिका। तर्हि ध्यानपूर्वकं भवन्तः शृण्वन्तु। एकदा एकस्य महोदयस्य विवाहः अभवत्। विवाहस्य द्वितीये दिवसे तस्य महोदयस्य भार्या तं महोदयं निष्कासितवती।
तं महोदयं निष्कासितवती। सः महोदय बहिः आगत्य मित्रेण सह वार्तां कृतवान्। किं कृतवान्? वार्तां कृतवान्। महोदयस्य मित्रः पृष्टवान्, भो महोदयः, भवतः पत्नी भवतं कथं निष्कासितवती? किं कारणं? भवतः तु विवाहः एव अभवत्, सा तु बहिः निष्कासितवती, ताडयित्वा निष्कासितवती। तर्हि किं कारणं जातं? कथम् एवम् अभवत्? स उक्तवान्, सा मां श्रृङ्खला याचितवती। किं याचितवती? श्रृङ्खला। श्रृङ्खला जानन्ति वा भवन्तः? श्रृंखला जानते हो आप हिंदी में क्या कहते हैं? चेन को हम लोग श्रृंखला बोलते हैं संस्कृत में। सः उक्तवान् यत् सा मां श्रृंखला याचितवती। मित्रम् उक्तवान् तर्हि भवान् श्रृंखलां न दत्तवान् वा? कस्य श्रृंखलां याचितवती? भवान् मित्रं स्वर्णश्रृंखलां दत्तवान् वा? न। सा श्रृंखलां याचितवती, भवान् स्वर्णस्य श्रृंखलां न दत्तवान्? न। तर्हि भवान् रजत श्रृंखलां दत्तवान् वा? सः महोदय उक्तवान्, न, अहं रजत श्रृंखलां न दत्तवान्। पुनः मित्रम् उक्तवान्, तर्हि भवान् कस्य श्रृंखलां दत्तवान्? सः उक्तवान्, सा श्रृंखलां याचितवती, अहं तु द्विचक्रिकायाः श्रृंखलां दत्तवान्। अनेन सः मां बहिः निष्कासितवती। भवन्तः अर्थं ज्ञातवन्तः? आप लोगों को समझ में आया? वान् महोदय, आं महोदय। बहु उत्तमम् अस्ति। जी जी महोदय, काफी समझ में आया। काफी समझ में आया ना? उसने कहा कि मेरे लिए चेन लाओ आप, जी। तो उसने चेन ला करके दे दी, तो उसने उसको पीट के भगा दिया दूसरे दिन। उसके दोस्त ने पूछा कि क्यों भगा दिया? कि बोले उसने चेन मांगी, मैंने दे दी। बोले कौन सी चेन मांगी? सोने की। तो चेन मांगी, कौन सी चेन दी? सोने की दी। बोले सोने की नहीं दी। तो चांदी की दी। बोले चांदी की दी। किसकी दी? बोले मैंने साइकिल की चेन दे दी उसको। अस्तु, तर्हि श्वः वयं पुनः मिलामः कक्षायां। सर्वे मिलित्वा कल्याणमन्त्रं वदामः। सर्वे शुभ रात्रि महोदय। हम कल्याणमन्त्रं वदामः मिलित्वा। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। अस्तु, धन्यवादः। शुभरात्रि सर्वेभ्यः। नमो नमः। महोदय, नमो नमः महोदय। हरि ओम महोदय।